ಈಗ ನೀವು ಅಡ್ಜಸ್ಟ್ ಮಾಡಿ ಇವಾಗ ಈಗ ಅಡ್ಜಸ್ಟ್ ಮಾಡಿ ನೀವು ಹೆಂಗೆ ಬೇಕು ಹಂಗೆ. ಥ್ಯಾಂಕ್ಸ್. ಪೂರ್ಣಕಾಂತ ಕುಶಬಲಸುಲಭ ಕ್ಲೇಶ ಸಂಮೋದ ಸಾಂದ್ರ ಆನಂದ ಮೋದಾನಂದದ ಮದನಾಹೀಂದ್ರ ದೇವೇಂದ್ರ ಸೇವ್ಯೆ ಮುಕುಂದೇ ಮಂದಿರೈಸ್ಮಿನ್ ನವಿರತಮುದಯನ್ ಮೋದಿನಾಂ ದೇವದೇವ उत्तप्तात्युत्कटत्विट् प्रकटकटकटद्वान संघट्टनोद्यत् विद्युत् व्यूढस्फुलिंग प्रकर विकिरणोत्पादितेद्बाधितांगान् उद्घाटं पाद्यमानः तमसि ततैतैः किंकरैः पंक्तिलेते पंक्तिर्ग्राम्णां गरिम्णां क्लपयति भवत् अस्मिन् अस्मद्गुरूणां हरिचरणचिरध्यान सन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिक स्वर्गिसेव्यां प्रपन्नः यस्तु दास्ते सास्ते अधिभवमसुलभक्लेशनिर्मोकमस्त प्रायानन्दं कथञ्चित् न वसति सततं पञ्चकष्टेति कष्टे सूक्षामान् वृक्षरक्षो रथकर्णकरक्षुण्ण विक्षोभिताक्षान् आमज्ञानन्दकूपे सुरमुखमुखरैर्पक्षिभिर्विक्षताङ्गान् भूयाश्रङ्मूत्रविष्टा कृमिकुलकलिले तक्षणात् शिक्ष्या वज्रकल्पा जलूका मातर्मे मातरिष्मन् पितृतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरैतः जन्ममृत्यामयानां गोविन्दे देहि भक्तिं भवति च भगवन् ऊर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणबृहतीं शाश्वतीमाशुदेव विष्णोरत्युत्तमत्वात् अखिलगुणगणैः तत्र भक्तिं गरिष्ठां संश्लिष्टे श्रीधराभ्याम् अमुमत परिवारात्मना सेवकेषु यः सन्दत्ते विरिञ्चित् श्वसनविहकपानन्तरुद्रेन्द्रपूर्वे स्वाध्यायं तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्त्वं तत्त्वज्ञान मुक्तिभाजः सुखयसि हि गुरो योग्यता तारतम्यात् आदत्से मिश्रबुद्धीन् त्रिदिवनिरयभू गोचरान् नित्यबद्धान् तामिश्रान् दाधिकाख्ये तमसि सुबहुलं दुःखयस्यन्यताज्ञान् विष्णोराज्ञाभिरुक्तं श्रुतिशतमितिहासादिचाकर्णयामः वन्देऽहं तं हनुमान् इति महितमहापौरुषो बाहुशाली ख्यातस्ते गृहोऽवतारः सहित ह्यः बहु ब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वान् अहरहरहितं निर्दहन् देहबाधाम् अंहो मोहापोहो यः स्पृहयति महतीं भक्तिमद्यापि रामे प्राक्पञ्चाशत्सहस्रैः व्यवहितममितं योजनैः पर्वतं त्वं यावत् सञ्जीवनाद्यौषधनिधिमधिकप्राणलङ्कामनैषी अद्राक्षीत् उत्पतन्तं तदोदगिरिम् उत्पादयन्तं गृहीत्वा यान्तं के राघवाङ्ग्रौ प्रणतमपि तदैकक्षणे त्वामिहि लोकः क्षिप्तः पश्चात् सलीलं शतमतुलमते योजनानां समुच्च तावद्विस्तारवांश्चाप्युपललवैव व्यग्रबुद्ध्या त्वयातः स्वस्वस्थानस्थिताति स्थिरसकलशिलाजालसंश्लेषनष्ट चेदाङ्गप्रागिवाभूत् कपिवरवपुषत्तेन मत्कौशलाय दृष्ट्वा दुष्टादिपोरस्फुटितकनकसद्वर्मकृष्टास्तिकूटं निष्पिष्टम् आटकाद्रि प्रकटतडतदाशङ्को जनोऽभूत् येनाजौ रावणारी प्रियनटनपटुर्मुष्टिरिष्टं प्रदेष्टुं किं नेष्टे मे सदेष्ट पदकटकतडित् कोटिभामृष्टकाष्ठः देव्यादेशप्रणीति द्रुहिणहरवराद्यरक्षो विघाता यासे मोद्यद्ययार्द्रः सह भुजमकरोत् रामनामा मुकुन्दः युष्प्रापे पारमेष्टे करतलमुतुलं मूर्तिं विन्यस्य धन्यं भूयप्रभूत प्रणयविकसिताब्जैक्षणस्पेक्षमाणः जग्ने निघ्नेन विघ्नो बहुलबलभकध्वंसनाद्येन शोचत् विप्रानुक्रोशपाशैः विदर्तिसुखैस्यैकचक्राजनानां तस्मै ते देव कुर्मः कुरुकुलपतये कर्मणा च प्रमाणां किर्मीरं दुर्मतीनां प्रथममतचयो नर्मणा निर्ममातः निर्मृत्नन्नत्ययत्नं विजरवरजरासन्दकायास्ति सन्धीन् युद्धे त्वं स्वद्वरे वा पशुमिव दमयन् विष्णुपक्षद्विडीशं
यावत् प्रत्यक्षभूतं निखिलमकभुजं तर्पयामासितासौ तावत्या योजितृप्त्या किमु वद भगवन् राजसूयाश्वमेधे श्वेलाक्षीणट्टहासं तवरणमरिहन् उद्गतोद्धामबाहो बह्वक्षो हिन्यनीकः क्षपणुसु निपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं च कर्ता स्वयमयमिह संवक्तुमानन्दतीर्थ श्रीमन्नामन् समस्तत्वमपि हि वयो पादपद्मं प्रपद्ये द्रुह्यन्तीं हृद्रुहं मां द्रुतपरिलबलाद्रावयन्तीमविद्या निद्रां विद्राव्य सद्यो रचनपटुमता पाद्यविद्यासमुद्रः वाग्देवी सासु विद्या द्रविणदविदिता द्रौपदी रुद्रपत्न्या युद्रिक्ता द्रागभद्रा त्रहयतु दयिता पूर्वभीमाज्ञयाते याभ्यां शुश्रूषराशि कुरुकुलजनने शस्त्रविप्रोदिताभ्यां ब्रह्मभ्यां बृंहिताभ्यां श्रीसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषाद्विवचनविशनाभ्याममुभ्यां तुभ्यं च क्षेमदेभ्यः सरसिजविलसलोचनेभ्यो नमोऽस्तु गच्छन् सौगन्धिकार्थं पतितः हनुमतः पुच्छमच्छस्य भीमः क्रोधत्तुन्नाशकत्वः त्वमुमुरुवपुषा भीषयामास चेति पूर्णज्ञानो कटुमती उत्कटो टोपगोपान् सत्वरत्वात् शरणदमया पूतयामासितारी सत्यमित्या कोशनवचनान् उत्कटस्थांस्ततान्यान् आयच्च स्वप्रियायै प्रियतमकुसुमं प्राणतस्मै नमस्ये दुष्टामितानां वक्रबुद्धिः वृद्धक्रोधैकवश्यः विमृगमणां निष्क्रियार्थं कष्टशास्त्रं पुस्तकं चक्रपाणि गुणगणनिलयं सारात् कतिपय पुनरैर्विशिष्टो ब्रह्माहं निर्गुणोऽहं विमुतमितमितैः भाषण्डवादः पाशजाल रक्षप्रमाण देवदारस्तृतीयः नाशमाशादशाशु धावन्तो श्रीलशीला विततशपथशापा शिवा शान्तशौर्या त्वद्व्याप्या सिंहनादे सपदिदृशे मायि गोमायवस्ते त्रिष्वप्येवावतारेश्वरिभिरपटुनं निंसितो निर्विकारः सर्वज्ञ सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः स्वच्छ स्वच्छन्दमृत्युः किञ्चित्रमात्र राधा यस्य त्रिधामा जगदुदवसकं किङ्करा शङ्कराद्या मधुमधुरालापमीषधारा पुरासे गोपशान्ता सुखदुर्गमनोपवचनापीयमानं संरक्ष्ये सुन्दरं तं दोहदीयमादानन्दमानन्दतीर्थ श्रीमद्वक्त्रेन्दुबिम्बं दुरितनुदुरितं नित्यदाहं कदानु प्राचीना जीर्णपुण्यो चैतदुरचरच्चारतश्चारुचित्तान् अत्युच्चान् रोचयन्तीं श्रुतिचितवचनां श्रावकांशोद्यचञ्चून् व्याख्यामुत्कातदुःखां चिरमुचितमहाचारयच्चारचिन्ते चित्रां चच्चास्त्रकर्तः चरणपरिचरान् श्रावयां स्मां किञ्चित् उपक्लुप्ते रुचिमणि ज्योतिषा सन्निषण्णं ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्यै विद्या सेवन्ते मूर्तिमत्यः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंस्तत्स्वपि विरतव भगवन् नर्ति तद्दो वधूषु सानुक्रोशैरजस्रं च निवृत्तिनिरयाद्युर्मिमाला महर्षे व्यक्तश्चिन्मात्रमूर्तिः न खलु भगवतः प्राकृतो जातु देहः समस्तश्रुतिहतमदमयस्तपूगं यदान्ध्रै
अस्तं लोकोपकृत्यै गुणगणनिलयः सूत्रयामास कृत्स्नम् योऽसौ व्यासाभिधानत्तमहमहरः भक्तितस्त्वत्प्रसादात् सद्यो विद्योपलब्धै गुरुतमम गुरुं देवदेवं नमामि आज्ञामन्यैरदार्यां शिरसि परिशरत् लक्ष्मीकोटिरकोटौ कृष्णस्याक्लिष्टकर्मा दददनुसरणातर्तितद्वैतसङ्गैः भूमा वागत्य भूमन्नसुकरमकरो ब्रह्मसूत्रस्य भाष्यम् दुर्भाष्यं व्यस्य दस्योर्मणिमत उदितं वेदसद्युक्तिविस्त्वम् भूत्वा क्षेत्रे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिः त्रिभुवनविशदे मध्यगेहात्यगेहे पारिव्राज्यादिराजः पुनरपि बदरिं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि संयुग्म्यतनुत च भवान् भारतार्थप्रकाशम् वन्दे त्वं तं सुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीशे श्रियउतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी तत्सरितमलजलासेकसाधिक्यसङ्गम् वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् सुब्रह्मण्याख्यसूरे सुतैति सुपुरुषं केशवानन्दतीर्थ श्रीमत्पादाब्जभक्तः स्तुतिमकृतहरे वायुदेवस्य चास्य तत्पादाच्चादरेण ग्रथितपदलसन्मालया त्वेतयाये सम्राज्यामूनमन्ति प्रततमधिगुणा मुक्तिमेते व्रजन्ति मन्तु अस्मान् पुरोहूतवैरिबलवन्मातङ्गमाद्यत्कटा कुम्भोच्चात्रिविपाटनादिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुरकराजारिदारातिदूर प्रध्वस्तद्वान्तशान्त प्रविततमनसा भाविताग्रातिवृन्दैः लक्ष्मीकान्तसमन्ततोऽपि कलयन्नैवेशितुस्ते समम् पश्याम्युत्तममस्तु दूरतरतोपास्तं रतो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोऽतिदाग्निस्फुरत् कद्यो ब्रह्मेश शक्रोत्कराः ॐ पुष्यति विश्वमानशग सायामला समार्या युजा सहस्रतेन सहसा सहस्रता मन्यलिङ्गो मन्यदेवासदेवो मन्यरोतावरुणो जगवेदा मन्यं विषयीनदेवानुशीर्यवायिनो मन्यो तपसा सजोषा तं त्वामन्यो अक्रदुष्टीराहं स्वातनूर्बलदेयायमेहि अयं ते अस्म्युपमे खेर्वां प्रतीदीनः सदुरे विश्वदायः मन्यो वज्रिन्नभिमावहनावतस्योरुतोऽध्यापे अभिप्रेहि दक्षिणतो भावमेधा वृत्राणि जङ्गना बभूरि जुहोमि ते तरुणं मत्को अग्रमुपाहुतां शुप्रतापि भव त्वया
वाय शत्रून् विभजस्व वेदवोजो विमानो विमृदो नुदस्व सहस्वमन्यो अभिमाति तस्मै मृणन् मुणन् प्रमृणन् प्रेहि शत्रून् उग्रं ते पादो नन्वारुरुद्रे वशी वशं नयस एकजत्वम् एको बहुनामसि मन्यवीडितो विषं विषं युधये संशिशादि अकृत्तरुक्वया युजा वयं द्युमन्तं घोषं विजयाय कृण्महे विजेषसुदिन्द्र युवानवप्रोस्माकं मन्योऽधिपाभयः प्रियं ते नाम सहुरे गुणीमति विद्वातमुत्संयुत आवभूत आदूत्या सहजा वज्रसायक सहो विवर्ष विभूत व्युत्तरम् क्रत्वा नो मन्यो सहमेत्येदि महाधनस्य पुरुहूत संसृजि संसृष्टं धनमुदयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः लियं ददाना हृदये शत्रवपराजितो अपनिलयन्ताम् शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तशिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अतातस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते अथादिलोकं पृथिवीपूर्वरूपं ध्योरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथादिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथादिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथादिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अदराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासंहिताः य एवमेता महासंहिता व्याख्याता वेदः सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा मृषभो विश्वरूपः
छन्दोऽभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा क्षमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सा निस्वाहा श्रेयान्वस्य सोऽसा निस्वाहा तं त्वा भगप्रविशा निस्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे निबगाहं त्वयि मृजे स्वाहा यतापः प्रवतायन्ति यतामासाहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रविशेषोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवस्सु वरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थीं माहाचमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्गुंषि महीयन्ते भूरिति वा रुचः भुव इति सामानि सुवरिति यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठते भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम्
वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं धोर्दिशो वान्तरदिशा अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतस्याकाश आत्मा इत्यधिभूतम् अताद्यात्मं प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागुंसग्स्नावास्ति मज्जा एतदधिविदाय ऋषिरवोचत् पाङ्क्वं वा इदं सर्वं पाङ्क्वेनैव पाङ्क्नग्स्पृणोतीति ओमिति ब्रह्म ओमितीदं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुंशोमिति शस्त्राणि शगुंशन्ति ओमित्यद्वर्युप्रतिगणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतितयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारातीतरः तप इति तपो नित्यः पौरुषिष्टिः साध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धि तपस्तद्धि-तपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्गोर्वेदानुवचनम् वेदमनुच्याचार्योऽन्ते वासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्यप्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सिः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं चुतरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासने प्रस्वसितव्यं
श्रद्धया देवम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अताभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं वृषमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः मृत्युर्दावति पञ्चम इति शेषानन्दस्य मीमागंसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते शतं मानुष आनन्दाः स एको मनुष्य गन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं मनुष्य गन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते शतमाजानजानां देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य चाकामः तस्य ते शतं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य ते शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं बृहस्पतेरानन्दाः स एक प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते शतं प्रजापतेरानन्दाः